ओम श्री गुरुभ्यो नमः। हरिः ओम। शुक्लांबरधरो विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानम् पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकम्। प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्तयेवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताक्षरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं ससृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राक्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्तिः सृष्टिः पञ्चाशदब्धमधुना स्ववयोर्धरूपम् एकं पराधमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलीये जगन्ति च त्वज्जठरं समेयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे पणिराजिशेषे चलैकशेषे भुवने श्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेद्या दिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तियुरजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य चत्वं जलगर्भशायिन् विलोक्यलोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात् मतया निजान्तस्थितेषु विश्वेषु ददात दृष्टिम् ततः स्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला सङ्क्षेपरूपं मुकुलायमानम् तदेतदम्बोरुह उन्मलन्ते कलेबरात्तोयपते पथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः वदाम विद्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे निधरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विजिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन् अनुपात्मकल्पे त्वमिष्टमुत्थापित पद्मयोनिः अनन्तभूमा मम रोगराशिं विरुन्दिवातालयवास विष्णो
नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनम्। चितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशो विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितम् कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् कयेष कमलोदरे महति निःसहायोऽह्यहम् कुतस्विदिदमम्बुजम् समजनीति चिन्तामगात् अमुष्य किशरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालन्दराध्वना प्रयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढसमाधि बन्धोलसत्प्रबोधविशदीकृतः सकलु पद्मिनी सम्भवः अदृष्टचरमद्भुतम् तव हि रूपमन्तर्दृशा प्रचष्ट परितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोलसत्कटकहारकेयूरयुं मणिस्फुरितमेखलम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभम् दलतलोल्लसत्कौस्तुभम् वपुस्तदै भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या कृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णितः स्वगुणबंहिमा पाहि माम् तपस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विदे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटे युधिर्य गिरमादधा मुदित चेतसौ वेधसम् शतं कृततपास्ततः सकलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवत्फलविजृम्भितः पवनपातसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितफलोऽथ भवत्प्रसादात् अम्बोजयोनिरसृजत् किल जीवदेहान् स्तासूनि भूरुगमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां स सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्जमनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः
नामानि मे कुरु पदानि च यादौ रुरोद किल तेन स रुद्रनामाम् एकादशाक्वयतया च विभिन्न रूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्य दत्त च पदानि भवत्प्रणुन्नः ताः प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्गसम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजा सृजतपश्चर मङ्गलायेत्याचष्टतं कमलभूर्भवतीरितात्मा तस्यात सर्ग रसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठ दक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः कर्माधिकानपि सुजन्नत कर्धमञ्च वाणी विदाय विधिरङ्ग च सङ्कुलोऽभूत् तद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य श्रीपुंसभावमभजन् मनुतद्वधूभ्याम् ताभ्याम् च मानुषकुलानि विवर्धयं स्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रभेदिरे मारुतमन्दिरेश मनोजनैश्चेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरद्धीतकक्ष्याः भवद्दिदृक्षून् भवनौ विभिक्षून् द्वास्तौ जयस्तान् विजयोऽभ्यरुन्धाम् तेषां च सिद्धे पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ बदराश्ययौ तौ परिस्मृतिर्नोऽस्त्विति तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष तकेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरब्धयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपन्यगादीः त्वदीयभृत्यावत काश्यपात्तौ सुरारिवीरा उदितौ दिदौ द्वौ सन्ध्यासमुत्पादन कष्टचेष्टौ तमौ च लोकस्य यमाभिवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् वृषान्यरुन्धान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः प्रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार कर्वाद्विनदन् ददावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयं स्वाम् भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुतालयेश
इति नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् चष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पाद युगौ व्यचिन्तीत आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थन्त्वदङ्घ्रियुगलम् शरणय्यत्तोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भि सदृशः समजृम्भथास्त्वम् अभ्रे तथा विडमुदीक्ष्य भवन्तमुच्चैः विस्मेरताव विदिरकात् सकसूनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुद्धितो मे नासापुटात् किमु भवेद् हृदस्य माया चिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सद्य स्थिताश्च मुनयो नुनुर्भवन्तम् तत्सोऽस्त्र हर्षुलमनाः परिणद्य भूयः तोयाशय विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारिपतिरूं परिधूम्रविधूररोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणः चूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीं शिशिरयन्नवतेरिधत्वम् तेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा दैत्यहतकेन रसातलान्ते सव्वेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंशाङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्गितैवाधिक पीवरात्मा उद्धूत घोरसलिला क्रीडावहारवपुरीश्वर पाहि रोगात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरद भवदन्वेषणपरम् चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपडुधी नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवतीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासा इति स मुनिना दर्शितपतः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदतात् अहोरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तम् इति सुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्टा शिरसि चकितां स्वेन महसा भयोधावादाय प्रसभमुदयुक्ता मृगविधौ गदापाणौ दैत्ये
त्वमपि हि गृहीतोऽन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता कनालोकौ सुख्यान् मिलति सुरसङ्गे धृतममुम् निरुन्ध्या सन्ध्यादः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् स्तव खलु गदायान् दितिभुवः गदागाधात् भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समाशिष्टो मुष्ट्या सकलु वितु दंस्त्वां समतनोत् गलन्माये माया त्वयि किल जगन्मोहनकरी भवच्चक्रज्योतिष्कणलवनिपातेन विदुते ततो माया चक्रे विततगणरोषान्दमनसम् गरिष्ठाभिर्मुष्टिप्रभृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः कलद्रक्तो वक्त्रा दपतदृष्टिभिः श्लाघितहतिः तदा त्वामुत्थाममुद्धाम प्रमदभर विद्योतिहृदयाः मुनीन्द्रासाङ्ग्राभिः स्तुतिभिरनुवन्नध्वरतनुम् क्वचिच्छन्दो रोमस्पि कुश गणचक्षुषि घृतम् चतुर्होदारोऽङ्घ्रौ तृगपि वदने चोदरयिडा रहा जिह्वायान्ते परपुरुषकर्णे च समसाः विभो सोमो वीर्यम् वरदकलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाग्यः कृणिषिणच्चाय भवस्तदीयवाचा निसर्गरसो निसर्गरम्यं भगवंस्त्वामद्भुतं समान् शिशेवे गरुडोपरि कालमेघगं कम्रं विलसत्केलि सरोजपाणिपद्मम् असितोल्लसिताननौ विभो त्वं वपुराविष्पुरुषे स्म कर्दमाय स्तुवके पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् पगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपतिष्ठ तदिष्टः समगात्तर्दममागधि प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य गर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां तिरशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा प्रहरद्देव पथ्येषु देवहूत्या
शतवर्षमतौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हि तज्जनोत्सुको न्यवात्सीत् निजभद्रुगिरा भवन्निषेवा निरताय मतद्देवदेवहूत्याम् कपिलस्त्वमजा यथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश परितं त्वं परिपाहि मां गदौगात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृतुपरुण्डे भक्तियोगस्तु शक्तिम् महदनुतमलभ्या भक्तिरेवाग्रसाध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् यपि हृदपि साक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाच्यते पुरुषोऽयं तदितु जसति यदितु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढम् दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलम् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणनीला कर्णनैः कीर्तनाद्यैः मैसुरसरितो गप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् श्रीजितोपाललाली विशतिः गृहसक्तो यातना मय्यभक्तः कपिलतनुरिति हूत्यै न्यगादीः युवति जठर किन्नो जातबोधोऽभ्यकाण्डे काण्डे प्रसवगलित बोधः पीडयोल्लङ्घ्य पाल्यम् लङ्घ्य बाल्यम् पुनरपि बदमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्म तु पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरदासौ भक्तयोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विदूयामयान्मे गुरुपवनपुरेश त्वय्यपादत्स्वभक्तिम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते